श्री पुष्पदंत उवाच महिम्न पारं ते परम विदुषो यज्ञ सदृशी सुदीर्घं मारीनामपि दधव सन्नास्त्वयि गिर अथावाच सर्व स्वमति परिणामावधिगुणन् ममापेश स्तोत्र हर निरपवाद परिकर अतीत पन्थानं तव च महिमा परो द्रव्ये द्रव्ये
मथन तैर्वेस्मित इव स्तुहन्ति मे नीत्वा न खलु ननु दृष्टमुखरता तवैश्वर्यं यत्नात् यत्परिविरञ्चित् हरिरद क्षोणीयन्ता शत
परिणता भी प्रतु
गिरम नवीमस्तत्पत्वम् वयमिह तुयत्वन्न भवसि प्रयेति स्त्रोवृत्ति श्रीभुवनमथो त्रीनपि सुरान् अकाराधे वर्णे श्रीभिरभिदधत्तेन विकृति पुरीयं ते धामम् बहल रजसे विश्वोत्पत्तो भवाय नमो नमः प्रबल तमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृश परिणति चेत क्लेशवश्यं क्वचेदं क्वच तव गुणसिमोल्लङ्घि निशर्ष्वदृष्टि इति चकितममन्दीकृत्य मां भक्तिराधात् वरद चरणयोस्ते वाक्यपुष्पोपहारं कसितगिरिसमं स्यात् कर्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामिष पारं न याति असुरसुरमुनीन्द्रैरर्चितैर्सेन्दुमौलैर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठ पुष्पदन्ताभिधानो रुचिरमलगुवृत्ते स्तोत्रमेतच्चकार अहर हर नवद्यं दुर्जते स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्त पुमान्य स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरदर्धनायो पुत्रवाकीर्तिमान् च महेशाना परो देवो महिम्नो नापरास्तुति अघोराना परो मन्त्रो नास्ति तत्त्वं गुरोवरं दीक्षादानं तपस्थितं ज्ञानं यागादिका क्रिया महिम्नास्तव पाठस्य कलां नार्हन्ति षोडश कुसुमदशन नामा सर्वगन्धर्वराज शिशुशशिधरमौले देवदेवस्य दास स गुरुनिजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्ष्ये दिव्य दिव्यं महिम्ना सुरवर मुनि पूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्य
प्राञ्जलिर्नान्यचेता व्रजति शिव समीपं किन्नरे स्तूयमानः स्तवनमिदमोघं पुष्पदन्त प्रणीतम् असमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहरे शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रियतां मे सदाशिव तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तं शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरेप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेश इति श्रीपुष्पदन्तविरचितं शिवमहिम्नस्तोत्रं सम्पूर्णम्।